संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम वर्णों के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में माहेश्वर सूत्रों के बारे में जानकारी प्राप्त करेंगे। भवतां सर्वेषां स्वागतम्। प्राक्तनपाठे वर्णपरिचयः कृतः। अद्य शिवसूत्रं प्रस्तौमि। व्याकरणं वाक्यं संस्करोति, पदमपि संस्करोति। इदं च अस्ति वाक्यं पाचकः ओदनं पचति। पाचकः अत्र कर्ता, ओदनः अत्र कर्म। क्रियाबोधकं तु पदमस्ति पचति इति। अत्र पाकक्रियायाः सत्वादेव पाचकस्य कर्तृत्वम्, ओदनस्य कर्मत्वम्। अतः अत्र वाक्यं संस्कर्तुम् इमानि त्रीणि पदानि अपि अपेक्षितानि। यदि पचति इति पदम् अत्र न प्रयुज्यते तदा किन्निरूपितकर्तृत्वं पाचकस्य, किन्निरूपितकर्मत्वम् ओदनस्य इति न ज्ञायते। अतः अत्र वाक्यं संस्कर्तुम् इमानि त्रीणि अपि पदानि अपेक्षितानि। अतः अत्र वाक्यस्य संस्कारः। राज्ञः पुरुषः राजपुरुषः इति अस्माभिः उच्चार्यते। अत्र राजपुरुषः इति तु समस्तं पदं, राज्ञः पुरुषः इति तु विग्रहवाक्यम्। राज्ञः पुरुषः इत्यत्र पदद्वयमस्ति, राजपुरुषः इत्यत्र तु एकमेव पदम् अस्ति। अत्र द्वयोः पदयोः संस्कारः क्रियते। विग्रहवाक्ये पदद्वयं श्रूयते राज्ञः पुरुषः इति, समासे तु श्रूयते एकमेव पदं राजपुरुषः इति। विग्रहवाक्ये श्रुतयोः द्वयोः पदयोः संस्कारः अत्र कृतः। अतः अत्र पदसंस्कारः वैयाकरणैः क्रियते। पदानां वाक्यानां च संस्कारार्थं वर्णाः अपि संस्करणीयाः भवन्ति। यदा वर्णसंस्कारार्थं प्रवृत्तः भवति वैयाकरणः तदा सः वर्णानेव अवलम्ब्य सर्वाणि अपि कार्याणि करोति। अत्र कश्चन क्लेशः। वाक्यसंस्कारे पदसंस्कारे च तावान् क्लेशः न भवति। अत्र कारणमस्ति। इदानीं वाक्यसंस्कारः क्रियते वैयाकरणैः सूत्रेण। पूर्वं मया उदाहृतम् इदं वाक्यं पाचकः ओदनं पचति। अस्य वाक्यस्य संस्कारार्थं कर्तुरीप्सिततमं कर्म, कर्मणि द्वितीया, स्वतन्त्रः कर्ता इत्यादीनि सूत्राणि तत्र अपेक्षितानि भवन्ति। किन्तु एषु सूत्रेषु वर्णः निमित्तत्वेन न आश्रितः। कर्ता यम् अभिप्रैति, कर्तुः ईप्सिततमः यः भवति सः कर्मसंज्ञां प्राप्नोति इत्येतावदेव तेन सूत्रेण उक्तम्। अत्र वर्णः निमित्तत्वेन न आश्रितः। यत्र समासः क्रियते, यथा कृष्णं श्रितः कृष्णश्रितः इति, अत्र अस्ति सूत्रं द्वितीया श्रितातीतपतितगतात्यस्तप्राप्तापन्नैः द्वितीयान्तं पदम् एतैः पदैः समस्यते। कृष्णं श्रितः कृष्णश्रितः। अत्र
पदमेव निमित्तत्वेन आश्रियते। किन्तु वर्णः यदा निमित्तत्वेन आश्रियते तत्र एषः क्लेशः भवति। यथा यण्सन्धेः नियमः वक्तव्यः, तदा वैयाकरणेन कीदृशः नियमः आश्रयणीयः भवति इति चेत् इ ई उ ऊ रू रू लृ इत्येतेभ्यः वर्णेभ्यः अ आ इ ई उ ऊ रू रू लृ ए ऐ ओ औ इत्येतेषु वर्णेषु परेषु इकारस्य ईकारस्य वा यकारादेशः, उकारस्य ऊकारस्य वा वकारादेशः, ऋकारस्य ऋकारस्य वा रेफादेशः, लृकारस्य लकारादेशः भवति इत्येवं नियमः वक्तव्यः भवति। यदि नियममेव एवं दीर्घतमं कथयामः चेत् तदा अष्टाध्याय्याम् अष्टौ अध्यायाः न द्विगुणिताः त्रिगुणिताः अध्यायाः भवेयुः। स्मरणे अपि महान् क्लेशः स्यात्। किन्तु अयमर्थः अत्यन्तं संक्षेपेण वर्णनीयः। वर्णनीयश्चेत् कश्चन उपायः आश्रयणीय एव। अतः एतादृशं सुलभम् उपायम् आश्रयितुं भगवान् पाणिनिः माहेश्वरसूत्राणि आश्रितवान्। अस्माकं परम्परायां तु श्रूयते एव महत् कार्यं यः करोति सः किञ्चित् तपः आचरत्येव। श्रुतिस्मृत्यादयः अपि बोधयन्तेव भगवदनुग्रहः सर्वत्र अपेक्षित एव इति। पाणिनिना यद्व्याकरणं रचितं, या च अष्टाध्यायी लोकाय दत्ता, तच्च कार्यं महदेव। इदानीमपि समग्रः लोकः एव सश्रद्धं स्मरति पाणिनिम्। एवं तर्हि तस्य पाणिनेः पृष्ठभूमौ किञ्चित् तपः अस्त्येव इति अवश्यम् अस्माभिः अङ्गीकरणीयम्। अतः एतादृशं महत् कार्यं प्रवृत्तं, महत् कार्यं कर्तुम् उद्युक्तः भगवान् पाणिनिः भगवन्तं महेश्वरम् उद्दिश्य तपश्चचार इति श्रूयते। तस्मिन्नेव समये सनकसनन्दनादयः अपि तपः चक्रुः इति श्रूयते। इदञ्च प्रसिद्धं पद्यं। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। इदं पद्यम् इदं बोधयति अस्मान् भगवान् पाणिनिः तपश्चचार। तुष्टः भवानीपतिः ईश्वरः तदा 14 वारं ढक्कां नादितवान्। सः नादः ढक्कायाः यः निःसृतः सः नाद एव 14 सूत्रत्वेन परिणतः इति वैयाकरणपरम्परायां प्रसिद्धिः अस्ति। यद्यपि तस्मिन्नेव काले सनकसनन्दनादयः अपि तपः चक्रुः, तेषां कः लाभः एतैः सूत्रैः इति चेत्
अस्य सूत्रस्य नामान्तरमस्ति ब्रह्मराशिः इति। महेश्वरात् आगतानि इमानि सूत्राणि अतएव माहेश्वरसूत्राणि। किन्तु सनकसनन्दनादीन् अपि उद्धर्तुमेव सः नर्तनं कृतवान्। तैस्तु व्याकरणं न रचितं, किन्तु तेषां विषये सः एतैः सूत्रैः कीदृशम् अनुग्रहं कृतवान् इति चेत् एतानि 14 सूत्राणि ब्रह्मा अपि प्रतिपादयति, अतएव ब्रह्मराशिः इत्यपि उच्यते। न भुक्त्वा ननक्तं प्रब्रूयात् ब्रह्मराशिः। 14 सूत्राणि इमानि यानि सन्ति, भुक्त्वा न ब्रूयात्, रात्रौ न ब्रूयात्, यतः अयं ब्रह्म प्रतिपादकः वर्णराशिः अस्ति इति। एवं क्रमेण तेषाम् अनुग्रहः। पाणिनिस्तु इमानि सूत्राणि एव अवलम्ब्य अष्टाध्यायीं रचयामास। तानि 14 सूत्राणि अत्र सन्ति। एतेषां पठनेन पाठनेन च पुण्यावाप्तिरस्ति इति तो अस्माकं तत्र प्रत्ययः विश्वासः वैयाकरणानाम्। अतः आदौ अहं पठामि, अनुपठन्तु भवन्तः। ऐ उण् रू लुक् ए ओं ऐ औच् हयवरट् लण यामांगणनम जभै घढधश जबगडदश ख फ छ ठ थ च ट तौ कपै श श सर हल। इमानि एव माहेश्वर सूत्राणि। आपने 14 माहेश्वर सूत्रों का परिचय प्राप्त कर लिया। संपूर्ण संस्कृत व्याकरण का आधार यह 14 सूत्र ही है। अत्र एकः लघुः उपायः आश्रितः इति मया पूर्वम् उक्तम्। अयम् आदिमः वर्णः अस्मिन् सूत्रे, अयम् अन्तिमः वर्णः नकारः। अनेन नकारेण सह अयम् अकारः यदि उच्चार्यते तदा तत्पदं किं स्वरूपं प्राप्नोति? भवान् कथयतु। अण् इति पदं सिद्धं भवति। इदानीं तकारेण सह यदि अकारः उच्चार्यते तदा किं पदं सिद्धं भवति? अट् इति पदं सिद्धं भवति। अट् इति पदं सिद्धं भवति। अत्र हकारः अस्ति, अत्र लकारः अस्ति। अनेन लकारेण सह अयं हकारः उच्चार्यते चेत् तदा किं पदं सिद्धं भवति? हल् इति पदं सिद्धं भवति। अत्र एकारः अस्ति, अत्र चकारः अस्ति। चकारेण सह एकारः इति उच्चार्यते चेत् किं पदं सिद्धं भवति? तेच् इति पदं सिद्धं भवति। इदानीं पश्यन्तु, अत्र इकारः अस्ति, अत्र नकारः अस्ति। अनेन नकारेण सह अयम् इकारः उच्चार्यते चेत् तदा किं पदं सिद्धं भवति? इन् इति पदं सिद्धं भवति। इन् इति पदं सिद्धं भवति। इदं मया किमर्थम् उक्तम्? अत्र लघुः उपायः आश्रितो भवति। कथं? प्रथमम् इदं पदम् उक्तं किमिति? अण् इति। यदा अ इ उ इत्येते त्रयः वर्णाः वक्तव्याः भवन्ति तदा पाणिनिः किं कथयति? अण् इति पदं तत्र उच्चारयति।
तदा न त्रीन् वर्णान् सः कथयति अ इ उ एतादृशः लघुः उपायः आश्रितः इति कृत्वा एव पाणिनि व्याकरणे सर्वत्रापि संक्षेपता अस्माभिः अनुभूयते। इदानीम् अत्र इदं दर्शयामि। अयं लकारः अस्ति, अयम् अकारः अस्ति। लकारेण सह यदि अकारः उच्चार्यते चेत् तदा किं पदं सिद्धं भवति? अल् इति पदं सिद्धं भवति। अल् इति पदं सिद्धं भवति। अल् इति पदं किं बोधयति इति चेत् सर्वे वर्णाः अत्र ये सन्ति तान् सर्वानपि वर्णान् अल् इति पदं बोधयति। अल् इत्यनेन सर्वे वर्णाः। अतएव अत्र स्वराणां बोधनार्थं व्यञ्जनानां बोधनार्थं च पदद्वयं सदा उच्चार्यते वैयाकरणैः। अनेन चकारेण सह यदि अकारः उच्चारितो भवति तदा अच् इति पदं सिद्धं भवति। अत्र केवलं स्वराः सन्ति। अनेन लकारेण सह अयं हकारः यदा उच्चार्यते तदा हल् इति पदं सिद्धं भवति। अत्र च केवलं व्यञ्जनानि सन्ति। अतः स्वरं बोधयितुं व्यञ्जनं बोधयितुं च केवलं पदद्वयम् अस्माकं पर्याप्तं भवति। अतः एतादृशः उपायः पाणिनिना आश्रितः। एतादृश उपायस्यैव वैयाकरणैः प्रत्याहारः इति व्यवहारः क्रियते। प्रत्याहारो नाम संक्षेपेण कथनं। प्रत्याहारः इति शब्दस्यैव अर्थः संक्षेपेण कथनम्। अतः अत्र संक्षेपेण विषयनिरूपणार्थमेव अयं प्रत्याहारः आश्रितः। प्रत्याहार विषये इतोपि अधिकम् अग्रिमपाठे वयम् अभ्यस्यामः। अद्य तु एतावान् पाठः पर्याप्तः। स्वस्त्यस्तु। अब आपने प्रत्याहार के बारे में जानकारी प्राप्त की। दिव्यं चूतरसं पीत्वा गर्वं नयाति कोकिलः। दिव्यं चूतरसं पीत्वा गर्वं नयाति कोकिलः। पीत्वा कर्दमपानीयं भेको रटरटायते। पीत्वा कर्दमपानीयं भेको रटरटायते। दिव्यं चूतरसं पीत्वा गर्वं नयाति कोकिलः। पीत्वा कर्दमपानीयं भेको रटरटायते। भेको रटरटायते। कोकिलः चूतरसं पीत्वा गर्वं न वहति किन्तु मधुरं गायति। पङ्कोपेतं जलं पीत्वा मण्डूकः सदा रटरटायते, अधिकं शब्दं करोति। लोके अपि अधीत वेदाङ्गः
विद्वान् विनयेन एकत्र तिष्ठति, ततः किञ्चित् स्वीकृत्य इतः किञ्चित् स्वीकृत्य यस्तिष्ठति सः बहु कथयति। अतः अल्पज्ञाः बहुकथकाः, विद्वांसः मितभाषिणः। कोयल दिव्य अम्र रस को पीकर भी गर्व नहीं करती है, किंतु मेंढक गंदे पानी को पीकर हमेशा गर्व से टरटराता रहता है। परीक्षित राजः अर्जुनस्य पौत्रः। सः पाण्डवानां मरणानन्तरं राजा अभवत्। सः विवेकी पंडितः च। प्रजानां क्षेमार्थं बहूनि कार्याणि अकरोत्। अथ कदाचित् सः मृगयार्थम् अरण्यं गतवान्। तत्समये सः सरस्वती नद्याः तीरे एकं दुष्टं पुरुषं दृष्टवान्। सः एकेन पादेन स्थितं श्वेतवृषभं दण्डेन ताडयन् आसीत्। तस्य पार्श्वे एका धेनुः आसीत्। तस्याः नेत्राभ्याम् अश्रूणि स्रवन्ति स्म। सः तद्दृष्ट्वा कुपितः दुष्टपुरुषस्य समीपं गत्वा पृष्टवान्, भोः, किमर्थं भवान् एतं वृषभं पीडयति? अहम् एतस्य देशस्य राजा अस्मि। मम शासने कारणं विना कस्यापि पीडनार्थं नास्ति अधिकारः इति। तथा सः वृषभं पश्यन् उक्तवान्, भोः, भवतः त्रयाणां पादानां नाशः कथं जातः? भवतः किमर्थम् एतत् कष्टम् इति। तदा वृषभः अवदत्, मम एतस्य कष्टस्य कारणं किम् इति भवानेव ऊहां करोतु। केचन वदन्ति इन्द्रियाणां कारणतः कष्टम् इति, अन्ये केचन वदन्ति पूर्वजन्मनः कर्मणां कारणतः इति, अपरे केचन वदन्ति दैवकारणतः इति। अत्र किं सत्यम् इति अहं न जानामि। कृपया भवानेव विचिन्त्य वदतु इति। परीक्षित् राजः किञ्चित् कालं चिन्तनं कृतवान्। सम्यक् चिन्तनात् सः ज्ञातवान् यद् एषः वृषभरूपः साक्षात् धर्मः एव। तपः, सच्चारित्र्यं, दया, सत्यं च एतस्य चत्वारः पादाः। तपसः, सच्चारित्र्यस्य, दयायाः च नाशात् इदानीं सत्यरूपः एकः एव पादः अवशिष्टः अस्ति। अधर्मस्य आश्रयभूतः कलिः एव एषः दुष्टपुरुषः। एषः इदानीं सत्यरूपम् एकं पादमपि भञ्जयितुं प्रयत्नं कुर्वन् अस्ति। पार्श्वे या स्थिता अस्ति धेनुः सा एव भूदेवी। अधर्मस्य पीडाम् असहमाना सा रोदनं करोति इति। अनन्तरं सः धर्मं भूदेवीं च दृष्ट्वा अवदत्, मास्तु भवतोः भीतिः इति। ततः सः कोशात् तीक्ष्णं खड्गम् आकृष्य कलिं संहर्तुम् उद्युक्तः जातः। तद्दृष्ट्वा भीत्या कम्पमानः कलिः परीक्षित् राजस्य पादौ गृहीत्वा क्षमां याचमानः शरणं गतवान्। शरणागतस्य संहारं कर्तुम् अनिच्छन् परीक्षित् राजः, यद्यपि भवान् भवतः प्राणान् रक्षितवान्, तथापि अधर्मबन्धुः भवान् मम राज्ये न तिष्ठेत्, निर्गच्छतु इतः इति आदिष्टवान्। तदा कलिपुरुषः, महाराज, अहं भवतः आज्ञां शिरसा पालयामि, किन्तु समग्रं भूमण्डलम् एव भवतः राज्यम्। एवं स्थिते अहं कुत्र वा वासं करोमि? यत्र कुत्रचित् वा मया वासः तु करणीयः एव। अतः यत्र अधर्मः, द्वेषः, मदः, वैरं, हिंसा इत्यादयः भवन्ति तत्र वा वासं कर्तुम् अनुज्ञां ददातु इति प्रार्थितवान्। एतेन धर्मस्य कापि हानिः न भवति इति ज्ञात्वा परीक्षित् राजः अनुज्ञां दत्तवान्। अतः एव इदानीमपि पण्डिताः वदन्ति, यत्र अधर्मः, द्वेषः, हिंसा इत्यादयः भवन्ति तत्र कलिपुरुषः निवसति इति। इसी के साथ ये पाठ अब यहीं समाप्त होता है। अगले पाठ में आपसे फिर भेंट होगी। तब तक के लिए धन्यवाद।